Rudra we do every year, Sahasralingachana. This year we thought we won't be able to do it because of COVID and travel plans, and everywhere there are so many restrictions. But suddenly there was a call from, as if God is calling us. And this ashram is closed for 7 months, and suddenly they said, for you, welcome. So we had followed all the COVID possible rules. What the power in the mantras, the yajnas and the brahmanas tapas, I have realized in this bhumi itself. Every year when you come to enlighten us, the power, the strength, the courage, the beams and vigor and vigilance and diligence and light, nothing is missing because of your coming, because the chanting of the mantra. Jagadamba Suta Rakshama, Jagadamba Suta Rakshama, Jayalambodara Pahima. Namah Shivaya. मम जन्माभ्या सा जन्म प्रभृति एतक्षण पर्यन्तं बाल्य यौवन कौमार वृद्धत्वेषु जाग्रत् स्वप्न सुषुप्ति अस्य यजमानस्य गोत्रस्य भारद्वाजस्य गोत्रस्य पूर्वाभाद्रा नक्षत्र जातस्य लक्ष्मी नृसिंहशर्मणो नामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बस्य तव मातृकस्य भारद्वाजस्य गोत्रवती भरणी नक्षत्र मेषराजौ जातवती रामलक्ष्मी नामधेयवत्याः क्षिप्रमेव सकलनदी स्नानफलसिद्ध्यर्थं क्षिप्रमेव यजमानस्य पुत्र पौत्र प्रपौत्राभिवृद्ध्यर्थं अस्य यजमानस्य गोत्रस्य गणाधिपतये नमः यज्ञोपवीतं समर्पयामि गन्धद्वारान्दराधरजान् नित्यपुष्टाङ्गरीषणी महागणाधिपतये नमः दिव्यश्रीचन्दनं समर्पयामि सर्वाणि रूपाणि विदित्य धीरः नामानि कृत्वा साम्राज्यं भोज्यं स्वराज्यं वैराज्यं भारमेत्यं महाराज्यमाधिपत्यं ईश्वरेकं सर्वभूतानां तामिह पप्पयेत्रियं परायणे दूर्वा आरोहन्त पुष्पणे पुण्डरीकानसमुद्रस्य ग्रहाय मे पुष्पाणि बान्धु सोमङ्गल्यं जास्तु स्वश्रेयसमस्तु प्रजापतिर्प्रीतागोषान्तरस्तु यङ्कृत्वा सर्ववेदस्य क्रियाकरणकर्मारम्भा श्वासोमना प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा पुण्यं पुण्याहं वादयिष्ये त्रिपुणोदा वीरमतीमसन्ना त्रिपुणोदाराशते दीर्घमायुः सविता पुरस्तात् सवितोत्तरात् सविता धरात् सवितानः सवितानो रासतान् दीर्घमायुः भवददागमानोऽह्न अङ्गे तुरसतामेतग्रे भागं देवभ्यावतधात्याग्निप्रतन्द्रमा स्थिरत दीर्घमायुः आपवन्तु देवसे दीर्घायत्वाय वर्तसे हृदागीर्णामन्यमानो मृत्युं मृत्योजो हवे वेदवेदोषो अस्माभिः प्रजाभिरण्यमृतत्वमस्याम् सकृते दातवेदपुलोकमग्ने कृणवस्योनम् अस्वनकोशपत्रिणं वीरमन्दं गोमन्दगो रयन्नहते स्वस्ति संवादञ्जामगितधा प्रधामागृद्धनञ्जा कलशमादाय प्राक्कलशे कञ्चित्
दिग्भागे पंचकोणाकारमण्डले अधिदेवता प्रत्यदेवतासेत शुक्रग्रहमावाहयामि स्थापयामि पूजयामि समग्निरग्निभिस्करच्छन्नस्तवरुसूर्यः संवादो वात्परवा अपसृतः यमाय सोमको सुरज यमाय जुहदा हविः यमको हेज्ञा गच्छत्यत्निदूतो अरङ्कृतः प्रजापतेन त्वरेतान्यन्यो विश्वाजातानि वरदा बभूवा यत्कामास्तेजोहमस्सन्नो अश्वभयग्स्यामपतयोरगेण अधिदेवता प्रत्यदेवतासेत सूर्यग्रहश्च पश्चिमदिग्भागे धनुराकारमण्डले शनिश्चरग्रहमावाहयामि स्थापयामि पूजयामि कया निश्चित्रा भवतु ते सदा व्रतत्सखा कया सदिष्टया वृता आयङ्गौ पृष्ठरक्रमे दशरन्मातरं मनः करोमि नमः पार्वतीपतये हर हर महादेव हर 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 सहस्राणसहस्रशो ये रुद्रादिभूम्यान् देशागो सहस्रयोजने वधन्वान् जन्मसे ललाटाय नमः ओम नमो भगवते रुद्राय ते नमस्कारन्यसेत् ओम मूर्धे नमः नासिकाय नमः ओम ललाटाय नमः मुखाय नमः कंठाय नमः हृदयाय नमः दक्षिणहस्ताय नमः वामहस्ताय नमः प्राङ्नाभ्ये नमः पादाभ्यां नमः तन्मे मनश्चव संकल्पमस्तु प्राणतो निमिषतो महित्वे गयत्राजा जगतो बभूवा अस्यद्वपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनश्चव संकल्पमस्तु आत्मना बलराजस्य विश्व उपासते प्रशसंयस्य देवायामृतंगस्य भृत्यः कस्मै देवाय हविषा विधेम तन्मे मनश्चव संकल्पमस्तु ओम ब्रह्मज्ञानं प्रथमं पुरस्तात् विषेपतस्रुचो मेन आभास बुद्ध्निया उपमास्य विष्ठा सदस्ययो नमसदस्य व्यवहारं विष्णुर्वचक्रमे त्रेधारतधेपदं समूढवस्य वाकुंसुरे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनान् मृत्योर्मुक्षीयमामृतात् घोरेभ्यः घोरेभ्यो घोरघोरधरेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः हर नमः पार्वतीपतये हर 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 राणिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमः स्तक्षभ्योऽर्थकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः सुकृभ्यो धनकृभ्यश्च वो नमो नमः मृगजभ्यस्मनिभ्यश्च वो नमो नमः स्वभ्यस्मवदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च चिदिकण्ठाय च नमः कवर्दिने च विद्युत्तकेशाय च नमः सहस्राक्षाय च नमो गिरिशाय च विष्टाय च नमो मीडुष्टमाय देशमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीजे च नमो वृद्धाय च संवर्धने च नमो अग्रगाय च प्रथमाय च नमः आचवेदाय च नमः शीघ्राय च शीघ्राय सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते
अस्तु रुद्ररूपेभ्यः स्वाहाय स्वाहा ब्रह्मणे नमः मध्यमध्यामृतमध्यं हस्तवृक्षाणं वृद्धा आचमनं समर्पयामि मनोन्मनाय नमः परमेश्वर ताम्बूलं समर्पयामि घोरेभ्यः कर्पूरनीराजनम् घोरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः नमः पार्वती पतये हर महादेव हर हर नमो वर्ष्याय च स्वाहा नमो मेघ्याय च विद्युत्याय च स्वाहा ॐ नम ईध्र्याय च रप्याय च स्वाहा नमो वात्याय च रेश्म्याय च स्वाहा ॐ नमो वास्तव्याय च वास्तवाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा ॐ नमस्ताम्राय च अरुणाय च स्वाहा नमः शङ्गाय च पशुपतये च स्वाहा ॐ नमो उग्राय च भीमाय च स्वाहा नमो अग्रे वधाय च दूरे वधाय च स्वाहा ॐ नमो हन्द्रे च हनीजसे च स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः स्वाहा ॐ नमस्ताराय स्वाहा नमः शम्भवे च मजो भवे च स्वाहा ॐ नमः शङ्कराय च मजस्कराय च स्वाहा नमः शिवाय च शिवतराय च स्वाहा ॐ नमस्तेभ्याय च कौल्याय च स्वाहा नमः पार्याय च भार्याय च स्वाहा ॐ नमः प्रतरणाय चोत्तरणाय च स्वाहा नमः आधार्याय च लाद्याय च स्वाहा ॐ नमः शस्प्याय च फेन्याय च स्वाहा नमः सिगत्याय च प्रवाह्याय च स्वाहा ॐ नमः हिरण्याय च प्रबध्याय च स्वाहा नमः केकोशिलाय च क्षजनाय च स्वाहा सप्तर्षयः सप्तधामः प्रियाणि सप्तधात्मागतन्त सप्तयो नेरा प्रणस्वाघृतेन स्वाहा देव्यानि मानुषादनो कश्यन्द्रर्विश्वानि विद्मना जगाति आजिनो मतजो देवजन्ति लग्नीजन्ति द्रविणं भिक्षमाणा सन्द्रसको सप्तदि खड्गस्पञ्चको हव्यवाहमृतं मानुषाणाम्
शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मदशिवः स हरिश्चेन्द्रः सोऽक्षरः परमस्वरात् योपाम् पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् क्षमाकरं मुदाकरं यजस्करं मनस्कृतं नमस्कृतान् नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनुञ्जजातिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तिदन्तकान्तमन्तकान्तिकात्मजं अचिन्त्यरूपमन्तहेनमन्तराय कृन्दनम् जयलम्बोदरा पाहि माम् जयलम्बोदरा पाहि माम् जगदम्बा सुता रक्ष माम् जगदम्बा सुता रक्ष माम् जयलम्बोदरा पाहि माम् श्रीशरणागत रक्ष माम् हे करुणानिधे पाहि माम् हे करुणानिधे पाहि माम् श्रीगणनाथ संरक्ष माम् श्रीगणनाथ संरक्ष माम् निज भक्ति मुदं देहि माम् निज भक्ति मुदं देहि माम् जयलम्बोदरा पाहि माम्। बोलो बोलो सब मिल बोलो ओम नमः शिवाय। बोलो बोलो सब मिल बोलो ओम नमः शिवाय। झूठ जटा में गंगाधारी झूठ जटा में गंगाधारी त्रिशूलधारी ढमरू बजाए ढम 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 ढमरू बजाए गूंज उठा ओम नमः
Namah Shivaya. Om Namah Shivaya. Hari Om Namah Shivaya. I was just talking yesterday to respected Ravi Rava Garu, what the power in the mantras, in the yajnas, and the brahmanas tapas, I have realized in this Bhumi itself. We are highly thankful to you, to most respected Ravi Rava Garuji, Amma Varuki, Miandaraki, that you are coming every year. This year it was yes, no, because of the great Mahakala, COVID Narayana. But it is His will. We cannot do as per our understanding. If we say that I have done is the greatest foolishness, it's not I, it's not she, it's a He, the H capital. We feel His divine presence here at all time, in all condition. And when you put a Akhanda Deepakam, after some time you have to put this wick little more up, pour little oil also, Tailam. Like this, every year when you come, you enlighten us. The power, the strength, the courage, the whims and vigor and vigilance and diligence and light, nothing is missing because of your coming, because the chanting of the mantras. God bless you all. May God be with you all. And may God protect you all. This is the function, Rudra Yajna, we do every year, Sahasralingachana. And this year we thought we won't be able to do it because of COVID and travel plans, and everywhere there are so many restrictions. But suddenly there was a call from, as if God is calling us. And this ashram is closed for 7 months. And suddenly they said, for you we were welcome. So we had followed all the COVID possible rules and maintained social distance, sanitizing. And we conducted the ritual from morning 7 to evening 7. It was wonderful. And this ritual is all about seeking God's blessings for the whole world. Loka samasta sukhino bhavantu. So asking God to give relief from this pandemic and seek the blessings and let the life be normal as early as possible. Let the vaccines come on its own, but without God's will, nothing will happen. Because there are so many people who are dying on one side, there is so much confusion in the society. Doctors and paramedics are doing their best, but still man psychologically down because economic slowdown, education is not moving. What direction to go, nobody knows. But for me, the only one direction always is seek the blessings of God. Request the Almighty, the Maheshwara, Parvati is like parents to the universe. So you ask them, you request them, they'll bless you and they can remove any pain whatsoever you have. So the great team I've got, though I'm not here, my team has organized everything in no time, like Bilba Patri, organizing everything so fast. And we wanted to go because the social distancing clause is there. The last minute, we wanted to go live. We wanted to go Zoom meeting, Facebook and YouTube. And we send the links to many people across the globe. Everybody enjoyed it. And there are about 50 people, more than 50 people, gave their Gotra Namas to recite in the puja for the blessings. And my priests have done fantastic job today. And everybody got the blessings and they must have seen live. I wish you good luck and have a great time and a great year ahead. Thank you so much. Om Namah Shivaya.